हर हर महादेव। ऋग्वेद शाखा श्रृंगेरी पद्धति पवमान पाठ। ओम श्री गुरुभ्यो नमः। हरि ओम। समिद्धो विश्वतस्पतिः पवमानो विराजते प्रीणन् वृषाकनित्रदत् तनूनपात् पवमान शृंगे शिशानो अर्षते अंतरिक्षेण रारजते ईडेन्यः पवमानो रगिर्विराजते द्युमान् मधोर्धाराभिरोजसा बर्हिः प्राचीनमोजसा पवमानस्तृणन् हरेः देवेषु देव ईयते उदातैर्जिहते बृहद्वारो देवीर्हिरण्ययेः पवमानेन सुष्टुताः सुशुल्पे बृहति मही पवमानो वृषण्यते नक्तोषासा न दर्शते उभा देवा नृचक्षसा होतारादैव्याहुवे पवमान इन्द्रो वृषा भारती पवमानस्य सरस्वतीडा मही इमन्नो यज्ञमागमन् तिस्रो देवी सुपेशसः त्वष्टारमग्रजां गोपां पुरोयवानमाहुवे इन्दुरिन्द्रो वृषा हरिः पवमानः प्रजापतिः वनस्पतिं पवमानमध्वासमं धिधारया सहस्रवर्षं हरितं भ्राजमानं हिरण्ययम् विश्वे देवाः स्वाहाकृतिं पवमानस्यागता वायुर्बृहस्पतिः सूर्योऽग्निरिन्द्रः सजोषसः मन्द्रगासो मधारया वृषा पवस्वदेवयोः अव्यो वारेष्वस्मयोः अभित्यं मध्यं मदमिन्द्रविन्द्र इति क्षरा अभिवाजिनो अर्वतः अभित्यं पूर्व्यं मदं सुबानो अर्ष पवित्र अभिवाजमुतश्रवाः अनुद्रप्सास इन्दव आपो न प्रवदासरन् पुनाना इन्द्रमाशत यमत्यमिव वाजिनं मृजन्ति योषणो दशा वने क्रीणन्तमद्यविं टङ्गोभिर्वृषणं रसं मदाय देववीतये सुतम्भराय संसृजा देवो देवाय धारयेन्द्राय पवते सुतः पयो यदस्य पीपयत् आत्मा यज्ञस्य ह्यासुष्वाणः पवते सुतः प्रत्नन्निपाति काव्यम् एवा पुनान इन्द्रयुर्मदं मदिष्ठवीतये गुहाजिदधिषे गिराः असिग्रमिन्दवः पथा धर्मन् ऋतस्य सुश्रियाः विदाना अस्य योजनं प्रधारा मध्वो अग्र्यो महीरपो विगाहते हविर्हविष्युवन्द्याः प्रयुजो वाचो अग्र्यो वृषावचक्रदध्वने सद्माभिसत्यो अध्वरः पर्यत्काव्या कविनृम्नावसानो अर्षते सुर्वाजी सिशासते पवमानो अभिस्पृधो विशो राजे एव सेदते यदे मुन्वन्ति वेधसाः अव्यो वारे परिप्रियो हरिर्वनेषु सेदते रेभो वनुष्यते मते स वायुमिन्द्रमश्विना साकं मदेन गच्छते ऋणायो अस्य धर्मभिः आमित्रा वरुणा भगं मध्वः पवन्त ऊर्मयाः विदाना अस्य शक्मभिः अस्मभ्यं रोदसे रयिं मध्वो वाजस्य सातये श्रवो वसो निसञ्जितम् एते सोमा अभिप्रियमिन्द्रस्य काममक्षरन् वर्धन्तो अस्य वीर्यं पुनानासश्च मूषदो गच्छन्तो वायुमश्विना तेनोधान्त सुवीर्यम् इन्द्रस्य सोमराधसे पुनानो हार्ति चोदया ऋतस्य योनिमासदं मृजन्ति द्वादशक्षिपो हिन्वन्ति सप्तधीतयाः अनुविप्रा अमादिषुः देवेभ्यस्त्वामदायकं सृजानमतिमेष्याः सङ्गोभिर्वासगामसे पुनानः कलशेष्वावस्त्राण्यरुषो हरेः परिगव्यान्यव्यत मघो न आपवस्वनो जहि विश्वा अपद्विषाः इन्दो सखायमाविशा वृष्ट्यं दिवः परिस्रवद्युम्नं पृथिव्या अधे
सहो नः सोमपुत्सुधाः ऋचक्षसन्त्वाभगमिन्द्रपेतं सर्विदं भक्षेमहे प्रजामिषम् परिप्रियादिवः कविः हरिः ओम्। धन्यवाद।